अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविधुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अस्माभिः अलौकिकसन्निकर्षे सामान्यलक्षण प्रत्यासक्तिः दृष्टमासीत्। तत्र किम् उच्यते ग्रन्थकारेण? सामान्यं न प्रत्यासक्तिः, सामान्यज्ञानमेव प्रत्यासक्तिः इत्युक्तमेव खलु। यदि सामान्यज्ञानम् इति वदामः तत्रापि ज्ञानमेव प्रत्यासक्तिः सन्निकर्षः, तदा ज्ञानलक्षणा तत्रापि ज्ञानमेव खलु सन्निकर्षः। द्वयोः मध्ये कः अन्तरः, कः भेदः? किमर्थं वयं तदा सामान्यलक्षणं स्वीकर्तव्यं, किमर्थं वयम् अन्यदा ज्ञानलक्षणं स्वीकर्तव्यम्? एकमेव अलं खलु इति शङ्का। ननु ज्ञानलक्षणा प्रत्यासक्तिः यदि ज्ञानरूपा, यदि सामान्यलक्षणापि ज्ञानरूपा, तत्रापि सामान्यज्ञानमेव इत्युक्तं खलु सन्निकर्षः, तदा तयोर्भेदः न स्यात्। अतः तयोः भेदः किम् इति शङ्कायां ग्रन्थकारः उच्यते, विषयी यस्य तस्यैव व्यापारः ज्ञानलक्षणः इति। विषयी यस्य विषयी तस्यैव व्यापारः ज्ञानलक्षणः इति। यदि सामान्यलक्षणा प्रत्यासक्तिः तदाश्रयस्य ज्ञानं जनयति। यदि सामान्यलक्षणा सन्निकर्षः वर्तते, सामान्यलक्षणः सन्निकर्षः या सामान्यलक्षणा प्रत्यासक्तिः इत्यपि वक्तुं शक्यते। तत् किं भवति, तदाश्रयस्य ज्ञानं जनयति। यदा उदाहरणं पश्यामः, सामान्यलक्षणा घटादिस्वरूप सन्निकर्षः प्रत्यासक्तिः वर्तते। तदाश्रयस्य सामान्य आश्रयस्य धर्मिणः घटाश्रयाणां घटवद्भूतलादीनां देशान्तरेण कालान्तरेणानामपि ज्ञानम् अलौकिकसाक्षात्कारं जनयति। सामान्यलक्षणीया तत् सामान्यलक्षणज्ञानं किं भवति, यत्र सामान्यलक्षणा घटादिस्वरूपः सन्निकर्षः भवति, आश्रयस्य इत्युक्ते घटाश्रयाणां घटवद्भूतलः घटवान् कपालः इति देशान्तरेण कालान्तरेणापि ज्ञानम् अलौकिकसाक्षात्कारं करोति। किन्तु ज्ञानलक्षणा प्रत्यासक्तिस्तु यद्विषयकं ज्ञानं तस्यैव प्रत्यासक्तिः इति। ज्ञानलक्षणा प्रत्यासक्तिः विषये यद्विषयकं ज्ञानं भवति, तत्र यद्विषयकं ज्ञानं भवति तस्य आश्रयस्य अलौकिकसाक्षात्कारं भवति इति। अत्र आश्रयस्य नास्ति, यद्विषयकं ज्ञानं भवति तस्यैव प्रत्यासक्तिः, तत्र तस्यैव सन्निकर्षः भवति। उदाहरणं पश्यामः चेत्, सुरभिचन्दनम् इत्यत्र यस्य सौरभादेः विषयी ज्ञानं भवति तस्यैव सौरभादेः एव व्यापारः सन्निकर्षः ज्ञानलक्षणः। तदे किम् उच्यते, इदानीं वयं पश्यामः, अत्र अयम् अर्थः, प्रत्यक्षं सन्निकर्षं विना भानं न सम्भवति खलु। सन्निकर्षं विना प्रत्यक्षं भवति वा इत्युक्ते भानं न सम्भवति। तथा च सामान्यलक्षणां विना धूमत्वेन सकलधूमानां वह्नित्वेन सकलवह्नीनां च भानं कथं भवेत्? यदि सामान्यलक्षणा न स्यात्, वयं न स्वीकुर्मः, ज्ञानलक्षणया एव कार्यं वयं करिष्यामः इति वदामः चेत् सामान्यलक्षणा नास्ति इति चिन्तयामः। धूमत्वेन सकलधूमानां वह्नित्वेन सकलवह्नीनां च भानं भवति वा? तत्र प्रत्यक्षम् अलौकिकप्रत्यक्षं भवति वा इति चेत् न भवति। अतः तदर्थं ज्ञानसामान्यलक्षणा स्वीक्रियते तत्र। अतः प्रत्यक्षविषयता व्यापकं सन्निकर्षत्वं भवति इत्यत्र। यत्र च व्यापकाभावः सन्निकर्षाभावः तत्र व्याप्याभावः प्रत्यक्षविषयत्वाभावः अवश्यं स्यात्। अतः तत्र प्रत्यक्षार्थं किं भवति, अस्माकं सामान्यलक्षणा स्वीक्रियते। न च सकलवह्निधूमभानाभावे का क्षतिः इति वाच्यं भवतु। सकलवह्निधूमभान अभावं भवतु, प्रत्यक्षाभावं भवतु, तत्र का हानिः इति वाच्यं। यतः प्रत्यक्षधूमे वह्निसम्बन्धस्य गृहीतत्वात्, प्रत्यक्षधूमे धूमः यदा प्रत्यक्षं भवति तदैव खलु तत्र धूमस्य वह्निसम्बन्धस्य गृहीतत्वं भवति, व्याप्तिः गृहीतं भवति। अन्यदा तदा अन्यधूमस्य च अनुपस्थितत्वात्, अन्यधूमः तत्र वर्तते वा, तत्र अनुपस्थितिः स्यात् खलु। तत्र
अस्माकम् अलौकिकभानं कथं भवति अतः अनुपस्थितत्वात् धूमः वह्निव्यापः न वा इति संशयः न न भवति संशयः अनुपपत्तेः संशयः एव न भवति प्रत्यक्षधूमे यदि धूमः प्रत्यक्षः भवति वह्निसम्बन्धस्य तत्र गृहीतत्वात् धूमः अस्ति वह्निः तत्र अस्ति इति वयं स्वीकुर्मः एवमेव स्वीकरणेन अन्यधूमस्य च अनुपस्थितत्वात् तत्र अन्यधूमः न वर्तते अलौकिकसाक्षात्कारः यत्र यत्र धूमः तत्र तत्र वह्निः इति यदा वयं वदामः खलु तदा सकलधूमानां सकलवह्नीनाम् अनुपस्थितिः तत्र तत्र अलौकिकप्रत्यक्षज्ञानं न भवति यतः अनुपस्थितत्वात् धूमः वह्निव्याप्यः वा न वा इति संशयः एव न भवति यतः प्रत्यक्षधूमे वह्निसम्बन्धः गृहीतः एव स्वीकृतः एव भवति तत्र सन्देहस्य किञ्चिदपि अवकाशः एव न भवति सन्देहः किमर्थम् अस्माकम् आवश्यकं भवति इत्युक्ते अनुमानार्थं मन्मते तु इत्युक्ते नैयायिकमते सामान्यलक्षणया सकलधूम उपस्थितौ सामान्यलक्षणासन्निकर्षेण सकलधूमस्य उपस्थितिः भवति कालान्तरीय देशान्तरीयधूमेपि वह्निव्याप्यत्वसम्भवः भवति इदानीम् इति नास्ति तत्र कालान्तरेण यदा अतीतकाल अनागतादिकालेष्वपि कालान्तरीय देशान्तरीयधूमेष्वपि वह्निव्याप्यतायां धूमः वह्निव्याप्यः वा न वा इति सन्देहः भवति नैयायिकस्य मते तु सामान्यलक्षणया धूमत्वसन्निकर्षेण सकलानां कालान्तरेण देशान्तरेण धूमानाम् अलौकिकसाक्षात्कारं भवति तदा भवति सति पर्वतीयादिधूमादौ वह्निव्याप्यत्वसन्देहः अयं वह्निसमानाधिकरणः न वा अयं पर्वतः वह्निमान् न वा इति संशयः जायते एव खलु पक्षः सन्दिग्धसाध्यवान् एव खलु तेन च पक्षतासत्त्वे भवेत् अनुमितिः तदा पक्षता भवेत् चेत् पक्षतासत्त्वे यदा तत्र संशयः भवति तदेव खलु अनुमितिः अतः सामान्यलक्षणस्वीकारः अस्माभिः भवति न च सामान्यलक्षणायाः स्वीकारे प्रमेयत्वेन सकलप्रमेयज्ञाने जाते सार्वज्ञत्वापत्तिः इति वाच्यं सामान्यलक्षणायाः स्वीकारं भवति तत्र प्रमेयत्वं सर्वत्र वर्तते खलु प्रमेयत्वेन सकलप्रमेयज्ञानम् अस्माकमपि भवति प्रमेयत्वं यत्र यत्र प्रमेयत्वं सर्ववस्तूनां प्रमेयज्ञानम् अस्माकमपि वर्तते एव खलु वयमपि जानीमः प्रपञ्चे पदार्थाः सर्वमपि वयमपि जानीमः तदा वयं सर्वज्ञाः वा सर्वज्ञापत्तिः अस्माकं भवति खलु इत्युक्ते भवति इति न वाच्यं यतः प्रमेयत्वेन सकलप्रमेयज्ञाने जातेपि अस्माकं घटः इति ज्ञानमस्ति पटः इति ज्ञानमस्ति गौः इति ज्ञानमस्ति मनुष्यः इति ज्ञानमस्ति सर्वज्ञानं जातेपि विशिष्य सकलपदार्थानाम् अज्ञातत्वेन सार्वज्ञाभावात् तदा विशेषभावः तत्र अणुपरिमाणं तद् अणुपरिमाणादिकं विशेष तत्र विशेषः कः इत्यादिकम् अस्माभिः न ज्ञातं प्रमेयत्वेन सकलप्रमेयज्ञानं तु ज्ञातमेव अस्माभिरपि अयं घटः इति वक्तुं शक्यते इयं गौः इति वक्तुं शक्यते सर्वमपि अस्ति किन्तु तत्र विशेषभावः किं वर्तते इति तत्र विशेषं किमिति तादृशज्ञानम् अस्माकं नास्ति इति कारणात् तत् अस्माकम् अज्ञातम् इति कारणात् अज्ञातत्वेन सार्वज्ञ अभावात् वयं सर्वज्ञाः न भवेम ईश्वरः एव सर्वज्ञः सर्ववित् भवति सामान्यलक्षणस्वीकारे प्रमेयत्वात्मक सामान्यसन्निकर्षेण सप्तपदार्थात्मक सकलप्रमेयज्ञाने प्रत्यक्षात्मके जाते सति यदि अयं सन्निकर्षेण प्रमेयात्मकज्ञानं सन्निकर्षेण प्रत्यक्षात्मकं भवति सप्तपदार्थानां जगति सप्तपदार्थाः एव वर्तन्ते खलु सर्वेषामपि ज्ञानम् अस्माभिः भवति अस्माकमपि भवति चेत् सर्वज्ञत्व आपत्तिः वयमपि सर्वज्ञाः भवेम इत्युक्ते प्रमेयत्वेन सकलसप्तपदार्थात्मकप्रमेयानां मानसप्रत्यक्षं ज्ञानं भवत्येव मानसप्रत्यक्षज्ञाने जातेपि सकलपदार्थानां विशेषणधर्मेण अज्ञानात् तत्र विशेषज्ञानं किं विशेषज्ञानं किम् इति तत्र स्थितविशेषाणां परमाणूनां सर्वत्र
तत्सर्वे ज्ञानम् अस्माभिः नास्ति इति कारणात्, अस्माकं नास्ति इति कारणात्, अज्ञानात् सर्वज्ञत्व आपत्तिः न भवति इति ग्रन्थकारेण उक्तमस्ति। एवं ज्ञानलक्षणायाः अस्वीकारे सुरभिचन्दनम् इति ज्ञाने सौरभस्य भारं कथं भवेत्? भवतु, वयं सामान्यलक्षणस्वीकारमेव स्वीकुर्मः। ज्ञानलक्षणस्वीकारस्य अस्माकं क्या आवश्यकता? द्वयोः स्तरे ज्ञानमेव खलु प्रत्यासत्तिः। भवान् वदति यदा सामान्यलक्षणः स्वीकारे एतत् सर्वमपि भवति, तत्र सकलधूमानाम् उपस्थितिः न भवति, अतः सन्देहः न भवति, अनुमानम् अनुमितिः न जायते। वयम् अङ्गीकुर्मः। ज्ञानलक्षणः किमर्थं स्वीकरणीयम् इति प्रश्नः। तदा पूर्वदिने घ्रात्वा अनुभूतस्य सुरभिचन्दनस्य प्रथमदिने वयं पश्यामः एकं चन्दनकाष्ठं पश्यामः। तत्र यः सुरभि अनुभूतः भवति अस्माकं घ्राणेन, अस्माकं घ्रात्वा अनुभूतस्य तस्य सुरभिचन्दनम् इति ज्ञानम् अस्माभिः भवति। अग्रिमदिने वयं दूरतः पश्यामः चन्दनकाष्ठं, तदापि वयं किं वदामः? सुरभिचन्दनम्, एतत् सुरभिचन्दनम् इत्येव वदामः। अग्रिमदिने दूरात् चक्षुसंयोगः तु अस्ति, किन्तु तत्र घ्राणस्य संयोगः अस्ति वा सुरभि इति वक्तुं नास्ति खलु। तत्र यज्ञानं सौरभस्य अस्माकं जातं सुरभिचन्दनम् इति वदामः, तादृशसौरभस्य यज्ञानं भवति, अलौकिकज्ञानं भवति। तत्र इन्द्रियसन्निकर्षः वर्तते वा? दूरात् वयं चन्दनकाष्ठं पश्यामः, सुरभिचन्दनम् इति वदामः। यद्यपि चक्षुसंयोगः चन्दनकाष्ठेन सह भवति, घ्राणसंयोगः तत्र सुरभित्वेन भवति वा? नास्ति खलु। तदा सौरभस्य ज्ञानम् अस्माकं कथं भवति? तत् अलौकिकज्ञानमेव खलु। तत्र इन्द्रियसन्निकर्षाभावेन केन सन्निकर्षेण सौरभस्य अलौकिकभावं स्यात्? सौरभस्य सुरभिचन्दनम् इति वदामः चेत् केन सन्निकर्षः तत्र वर्तते? अतः अस्माकं ज्ञानलक्षणसन्निकर्षः स्वीकार्यः एव तादृशस्थलेषु। यद्यपि सामान्यलक्षणयापि सौरभभानं सम्भवति, तदापि सौरभत्वस्य भानं ज्ञानलक्षणया, सामान्यलक्षणयापि सौरभभानं सम्भवत्येव खलु। किन्तु सौरभत्वस्य, तस्य धर्मस्य, तथापि सौरभत्वस्य भानं ज्ञानलक्षणया। यदि सौरभभानं सामान्यलक्षणया सम्भवतु, किन्तु सौरभत्वस्य भानं सम्भवति वा इति चेत् न सम्भवति। सौरभत्वस्य भारं तु ज्ञानलक्षणया एव सम्भवति। यतः जात्यखण्डोपाधि अतिरिक्तपदार्थज्ञानस्य किञ्चित् धर्मप्रकारकत्वनियमं वर्तते। सौरभं सौरभत्वम् इति तस्य धर्मप्रकारकत्वनियमं वर्तते, जाति अखण्डोपाधि अतिरिक्तपदार्थज्ञानस्य। अतः सौरभत्वजातौ तु सौरभभानं भवत्यपि सौरभत्वजातौ केनापि धर्मेण ज्ञानं न उत्पादयितुं शक्यते। ज्ञान अनुत्पादात् सौरभत्वस्य स्वरूपतः अलौकिकमानससाक्षात्कारः ज्ञानलक्षणाजन्यः एव। अतः सौरभ अलौकिकमानसप्रत्यक्षः केन भवति इत्युक्ते ज्ञानलक्षणया एव भवति, अस्माकं स्वीकार्यं भवति। अतः ज्ञानलक्षणापि आवश्यकमेव भवति। तदनन्तरं सामान्यलक्षणा प्रत्यासक्तिः अभूत्, ज्ञानलक्षणा प्रत्यासक्तिः अभूत्। तदनन्तरं तृतीयः सन्निकर्षः योगजो द्विविधप्रोक्तः युक्तयुञ्जानभेदतः। योगजः तृतीयः सन्निकर्षः, सः द्विविधः वर्तते, युक्तः युञ्जानः इति भेदात्। युक्तस्य सर्वदा भानं, युक्तः इत्युक्ते यस्य सर्वदा भानं भवति सः युक्तः भवति। अपरः अन्यत् इत्युक्ते युञ्जानस्य चिन्ता सहकृतः, यदा ध्यानं ददाति, चिन्ता तस्मिन् विषये चिन्ता करोति, तदैव तस्य भानं भवति। योगजः इति योगाभ्यासजनितः धर्मविशेषः, योगजः योगेन यत् जनितः भवति तादृशधर्मविशेषः यदि वयं पश्यामः चेत् अस्माकं श्रुतिस्मृतिपुराणादिषु प्रतिपाद्यविषयम् अस्ति। ज्ञानिनां योगिनां यदा तेषां त्रिकालज्ञानं भवति खलु, अनागतमपि वदन्ति अतीतमपि वदन्ति खलु, कथं भवति इत्युक्ते तेषां योगाभ्यासजनितः धर्मविशेषः तद्भवति। तादृश अलौकिकज्ञानं यद्यपि अज्ञ न स्यात्,
तत् अतीतविषये एव भवतु या अनागतविषये अपि भवतु ते योगिनः तेपि जानन्ति खलु। अतः तादृशसन्निकर्षः युक्त युञ्जानभेदतः योगजः इति द्विविधः भवति। युक्त युञ्जानरूप योगिद्वैविध्यधर्मस्य द्वैविध्यम् इति। अतः योगिषु यः युक्तः यः युञ्जानः इति द्विविधः भवति तदेव तेषां धर्मस्यापि द्वैविध्यं युक्तयुञ्जानभेदतः वर्तते। युक्तस्य तावद् योगधर्मसहायेन मनसा आकाशपरमाण्वादि निखिलपदार्थगोचरं ज्ञानं सर्वदैव भवितुमर्हति। यः युक्तः भवति योगधर्मसहायेन मनसा आकाशपरमाणादिषु परममहत्त्वपरिमाणं वा भवतु परमाणुपरिमाणं वा भवतु सर्वमपि ज्ञानं सर्वदा तस्य गोचरमेव भवति मानसप्रत्यक्षं भवत्येव। द्वितीयस्य इत्युक्ते युञ्जानस्य चिन्ताविशेषोऽपि सहकारी। तत्र यदा ध्यायते तस्मिन् विषये तदेव सहकारी चिन्ताविषयः तत्र सहकारी भवति तदेव तस्य ज्ञानं तावत् भवति। एवं यत्र धूमत्वेन धूलीपटलं ज्ञातं तत्र धूलीपटलस्य अनुव्यवसाये भानं ज्ञानलक्षणीय। तदेव यदा वयं चक्षुसंयोगेन धूलीपटलं दृष्ट्वा भ्रमात्मकज्ञानेन धूमविशेषके धूमत्वेन प्रकारत्वेन यदा सन्निकर्षः भवति इति अस्माभिः चिन्तितं खलु। तत्र धूलीपटलस्य अनुव्यवसाये तत्र अनुव्यवसायज्ञानं भवति चेत् तत्र भावं ज्ञानलक्षणीया एव भवति इति ग्रन्थकारः वदति। यदा धूमत्वेन धूलीपटलं जानामि इति अनुव्यवसायज्ञानं मनसा जातम् इति चिन्तयामः तत्र भ्रमांसविषयक अनुव्यवसायः मनस्संयोगसन्निकर्षजन्यः। तत्र भ्रमया यद् अनुव्यवसायः तादृशभ्रमांसविषयक धूमविषयक मनस्संयोगसन्निकर्षजन्यः एव भवति अनुव्यवसायः। धूमत्वांसविषयकः अपि वर्तते तत्र धूलीपटलांसविषयकाश्च अनुव्यवसायः मनस्संयुक्त आत्मसमवेत भ्रमात्मकज्ञानलक्षणा सन्निकर्षजन्यः। मनस्संयुक्त आत्मसमवेतम् आत्मनि यदा एवं भ्रमात्मकज्ञानम् उत्पद्यते तदपि ज्ञानलक्षणा सन्निकर्षजन्यः एव भवति। यदि धूलीपटलेन धूमत्वेन च सह मनसः लौकिकसन्निकर्षाभावात् यदि मनसः धूमत्वेन धूलीपटलेन लौकिकसन्निकर्षः भवितुम् अर्हति वा? इन्द्रियैः वा बाह्येन्द्रिय बहिरेन्द्रियेण एव खलु भवति तत्र बहिरेन्द्रियं नास्ति। मनसा एवं भवति वा इत्युक्ते लौकिकसन्निकर्षः मनसा न भवति तत्र। अतः धूमत्व असत्वाच्च तत्र धूमत्वं वर्तते वा सन्निकर्षार्थम् इति चेत् नास्ति। अतः सामान्यलक्षणापि तत्र न सम्भवति। अतः तत्र ज्ञानलक्षणया धूलीपटलं किञ्चित् धर्मधूमत्वप्रकारेण विषयीभवति। तत्र वयं ज्ञानलक्षणापि स्वीकर्तव्यं भवति सामान्यलक्षणापि स्वीकर्तुं भवति। तृतीयः योगजः युक्तयुञ्जानभेदः द्विविधः इति उक्तमेव ग्रन्थकारेण। धन्यवादाः।